सूर्यो देवता चंद्रमा देवता वसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता तिस्रे देवा देवता बृहस्पति देवतीन्द्रो देवता मे अस्तु दशवीर गो सर्वगण गो स्वस्तये आत्मसने प्रजासने पशुसने लोकसंज्ञभयसने अग्निं प्रजां बहुलां मे करोद्वन्नोपयो तो तस्मात्सु दत्ता कर्पूरगौरं करुणावतारम्। ओम आरार्ति के मध्ये पुष्पम हरे ओम तेन चरणकमलेषु मंत्रपुष्पाञ्जलिम् अर्पयामि तत्रादुः થોડી પાછી ખેંચજો. પંખો ચાલુ કરો. વધારે પીલું કરજો, પંખો વધારે મારે નહીં લાગવાના. બાજુ